नमस्काराः सुहृदः सिद्धान्तकौमुद्याः भ्वादिप्रकरणपाठे अद्य अष्टषष्ट्यधिकशततमे भवतां सर्वेषां स्वागतम् अस्ति। विगते पाठे शहमर्षणे इति धातोः रूपाणि निगदितानि, तत्र कानिचन सूत्राणि प्रक्रियायाम् उपस्थितानि, तानि व्याख्यातानि यथा सहि वहो रोदवर्णस्य उत्वविधानार्थं षोढा इति प्रयोगे, किंच परिषोढा इत्यत्र षत्वनिषेधार्थं सोढः इति सूत्रं, षोढरूपस्य सहेः सस्य षत्वं न भवति। ततः पर्यषहत पर्यसहत इति रूपद्वयं साधयितुं लङादिषु त्रिषु लकारेषु यत्र अडागमो भवति तत्र अड् व्यवधानेपि विकल्पेन षत्वं विधातुं षत्वविधायकं सूत्रं शिवादीनां बाढव्यवायेपि इति व्याख्यातम्। अग्रे रमक्रीडायाम् इति धातोः रूपाणि निगदितुं प्रारब्धम् आसीत्, मध्ये एव पाठविरामः सञ्जातः। लटि लकारे रूपाणि प्रोक्तानि, रमते रमेते रमन्ते इत्यादीनि। अस्य रमधातोः रूपस्य प्रयोगः एकस्यां सूक्तौ मनोहरो दृश्यते। सूक्तिरस्ति, अस्ति यद्यपि सर्वत्र नीरं नीरजराजितं रमते न मरालस्य मानसं मानसं विना। हृदयहारी पद्यं विद्यते, यद्यपि अन्यत्रापि विकसितैः कमलैः विलसितानि जलानि सरोवरेषु ह्रदेषु सन्ति, तथापि मरालस्य राजहंसस्य मनः तत्र तत्र न रमते। कुत्र रमते? मानसे एव रमते। मानसे अर्थात मानसरोवरे। राजहंसाः तत्रैव सुखेन निवसन्ति, नान्यत्र। मानसं मनः, मानसं मानसरोवरः। भिन्न भिन्नयोः अर्थयोः बोधके मानसं मानसम् इति द्वे पदे। तेन कः अलङ्कारो भवति? यत्र पृथक् पृथक् अर्थबोधकं समानं पदद्वयं भवति तत्र कश्चन अलङ्कारो भवति। कः अलङ्कारो भवति? यमक नामक यमक अलङ्कार। कनक कनक ते सौगुनी मादकता अधिकाय, या खाए बौराय जगह वा पाए बौराय। अत्र कनक कनक इति समानं पदद्वयं भिन्नयोः अर्थयोः बोधकम्। एकस्य कनक शब्दस्य अर्थः गोधूमः, अपरस्य कनक शब्दस्य अर्थः कनक शब्दस्य गोधूमः अर्थस्तु हिंदी भाषायां प्रचलितः, पंजाबी भाषातः आगतः कनक इत्युच्यते। धत्तूरा इति कनक शब्दस्य अर्थः। अपरस्य कनक शब्दस्य अर्थः सुवर्णं। मादकता कुत्र अधिका वर्तते? धत्तूरे वा सुवर्णे वा?
कुत्र मादकता अधिका अस्ति? सुवर्णे अस्ति। कथं? धत्तूरं तु खादित्वैव जनः मदान्धो भवति, मदमत्तो भवति, परं सुवर्णं तु हस्ते गृहीत्वैव जनः मदान्धो भवति। तत्र भक्षणस्य आवश्यकता नास्ति, दर्शनमात्रेणैव प्राप्तिमात्रेणैव भवतु, विषयान्तरं जायते। अग्रे रूपाणि वक्तव्यानि। रमधातोः लिटि लकारे रूपाणि। एत्वाभ्यास लोपो भवतः, अतः लिटि रूपाणि भवन्ति। रेमे रेमाते रेमिरे, रेमिषे रेमाथे रेमिध्वे, रेमे रेमिवहे रेमिमहे। अयं धातुः अनिट् वर्तते। अनिट्त्वेपि लिटि लकारे इडागमो भवति। केन केन नियमेन भवति? क्रादि नियमेन। क्रे श्रे भ्रे ब्रे स्तु द्रु श्रु श्रुवो लिटि। प्रकृत्याश्रयः प्रत्ययाश्रयो वा यावान् यण निषेधः स लिटि चेत् तर्हि क्रादिभ्यः एव नान्येभ्यः। क्रादि भिन्नतया रमधातोः परस्य बलादेः आर्धातुकस्य लिटि यण निषेधो न भवति, अपि तो इडागमो भवत्येव। अतः था सह से इत्यादेशे मध्यम पुरुषैकवचने तस्य बलाद्यार्धातुकत्वात् क्रादि नियमेन नित्यम इडागमे रेमिषे इति रूपम। तथैव मध्यम पुरुष बहुवचने द्वे इत्यस्य इडागमे रेमिद्वे। एवं उत्तम पुरुष द्विवचने बहुवचने च वहे महे इत्यनयोः इडागमे रेमिवहे रेमिमहे इति रूपम्। अग्रे लुटि लकारे इडागम निषेधे एकाच उपदेशे नुदात्तात् इत्यनेन रूपं भवति। रन्ता रन्तारौ रन्तारः, रन्तासे रन्तासाते रन्ताद्वे, रन्ताहे रन्तास्महे रन्तास्महे। एवमेव लिटि लकारेपि इडागम निषेधे मकारस्य अनुस्वारे रूपाणि भवन्ति। रंस्यते रंस्येते रंस्यन्ते, रंस्यसे रंस्येथे रंस्यद्वे, रंस्ये रंस्यावहे रंस्यामहे। लोटि रमतां रमेतां रमन्तां, रमस्व रमेथां रमध्वं, रमई रमावहै रमामहै। लङि अरमत अरमेतां अरमन्त, अरमथाः अरमेथां अरमध्वं, अरमे अरमावहि अरमामहि। विधिलिङि रमेत रमेयातां रमेरन्, रमेथाः रमेयाथां रमेध्वं, रमेय रमेवहि रमेमहि। आशीर्लिङि रंसीष्ट रंसीयास्तां रंसीरन्, रंसीष्ठाः रंसीयास्थां रंसीध्वं, रंसीय रंसीवहि रंसीमहि। लुङि अरंस्त अरंसातां अरंसत, अरंस्थाः अरंसाथां अरन्ध्वं, अरंसि अरंस्वहि अरंस्महि। लृङि अरंस्यत अरंस्येतां अरंस्यन्त, अरंस्यथाः अरंस्येथां अरंस्यध्वं, अरंस्ये अरंस्यावहि अरंस्यामहि। एवं च रमधातोः सर्वेषु लकारेषु रूपाणि उक्तानि।
अयं धातुः यदा विपूर्वकः भवति तदा आत्मनेपदी न भवति, अपि तु परस्मैपदे प्रयोगो भवति। उच्यते भाषणकर्तृभिः भाषणान्ते किं विरमामि, विरमामि इत्युच्यते। अयमेव धातुः, रम धातुः विपूर्वकः वर्तते। तत्र क्रीडा अर्थो न भवति, अपि तु विरामः अर्थो भवति। वचन विराम, विरमणं विरामः। इदानीं भाषणात् विरमामि, अर्थात् अत्रैव भाषणं समापयामि। तत्र आत्मनेपदं कुतो न भवति? सूत्रमस्ति व्याङ् परिभ्यो रमः। अनेन सूत्रेण विपूर्वकस्य आङ्पूर्वकस्य परिपूर्वकस्य च रम धातोः आत्मनेपदस्थाने परस्मैपदम् एव भवति। विरमति, आरमति, परिरमति, अतएव प्रयोगो भवति विरमामि। परस्मैपदे प्रयोगोऽपि स्मरणीयः। लटि विरमति, लिटि विरराम, विरेमतुः विरेमु। लुटि विरन्ता, लिटि विरंस्यति, लोटि विरमतु, लङि व्यरमत्। अडागमात् पूर्वः उपसर्गः प्रयुज्यते, वि अरमत् व्यरमत्। अग्रे विधिलिंगि विरमेत्, आशीर्लिंगि विरम्यात्, लुङि व्यरंसीत्। वि इति उपसर्गयोगः अरंसीत् इत्यत्र भवति, व्यरंसीत्। लृङि व्यरंस्यत्, वि अरंस्यत् यानी व्यरंस्यत्। व्यरंसीत् इति विपूर्वकस्य रम धातोः परस्मैपदे यः प्रयोगः, तस्य अतीव मनोहारी प्रयोगो वर्तते। भवभूति कृते उत्तररामचरिते। स्मर्यते पद्यं? मालिनी छन्दसि वर्तते। किमपि किमपि मन्दं मन्दमासक्तियोगा दविरलितकपोलं जल्पतोरक्रमेण अशिथिलपरिरम्भ व्यापृतैकैकदोष्णो रविदितगतयामा रात्रिरेव व्यरंसीत्। पद्यस्य अन्ते प्रयोगो वर्तते व्यरंसीत्। रात्रिरेव व्यरंसीत्, रात्रिरेव विगता संजाता, प्रातः काल संजातः। व्यरंसीत् इति सुंदरः मनोहरः प्रयोगो वर्तते। आत्मनेपदिनः अपि रम धातोः विपूर्वकत्वात् परस्मैपदे प्रयोगो वर्तते। लुङि लकारे व्यरंसीत् इत्यत्र। व्यरंसीत् इति प्रयोगे को धातुः? रम धातुः। स यद्यपि आत्मनेपदी तथापि विपूर्वकत्वात् परस्मैपदे प्रयुज्यते। भवतु। अग्रे सरामः। अग्रे अस्ति अथ कसन्ताः परस्मैपदिनः।
अग्रे ये धातवः आयान्ति ते परस्मैपदिनः सन्ति। कम धातुं यावत् कष धातुं यावत् अन्ते धातुः आगच्छति कस गतौ इत्येतत् पर्यन्तम्। कति धातवः सन्ति? सप्त। एते सप्त धातवः परस्मैपदिनः सन्ति। तत्र प्रथमो धातुः वर्तते षड्लृ विसरणगत्यवसादनेषु। शोपदेशः अयं धातुः। धात्वादेश शः सः इति मूर्धन्यस्य षकारस्य दन्त्यादेशो भवति। लृ इति इत्संज्ञको वर्तते, अतः लृदित् धातुः अस्ति। लृदित्वस्य फलं पुषादि द्युताद्य लृदितः परस्मैपदेषु इति लुङि च्लेः स्थाने सिजादेशं बाधित्वा अङ्गादेशः। धातोः अर्थाः सन्ति विसरणं, गतिः, अवसादनं च। विसरणम् अयम् अर्थः पूर्वमपि आगतः अस्ति। अवयवानां शैथिल्यं यद् भवति, यदि किञ्चित् वस्तु बहुषु दिनेषु व्यतीतेषु विकृतिम् आयाति, तदा तत्र तद्गतानां सूक्ष्माणाम् अवयवानां शैथिल्यं जायते। हिंदी भाषायाम् उच्यते सड़ना, सड़ना, गलना। तस्मिन्नेव अर्थे विसरणम् इति प्रयोगः वर्तते। तस्मिन् अर्थेपि अयं धातुः अस्ति, गतौ अर्थे अपि अस्ति, किञ्च अवसादे अर्थे अपि अस्ति। अवसादस्तु अस्यैव धातोः रूपम् अव इत्युपसर्गपूर्वकस्य सदधातोः घञ् प्रत्यये अवसादः इति प्रयोगः। तस्यैव अवसादनम् इति शब्दान्तरम्। अस्य सदधातोः स्थाने सार्वधातुकेषु लकारेषु शीति प्रत्यये परतः शपि परतः किं भवति? पादीनां धातूनां स्थाने पिबादयः आदेशाः भवन्ति। केवलं सार्वधातुक लकारेषु शीति प्रत्यये परतः भवति। सूत्रमस्ति पाघ्राध्मास्थाम्ना दण दृश्यर्ति सर्ति शद सदाम पिब जिघ्र धम तिष्ठ मन यच्छ पश्यर्छ धौ शीय सीदा। महति सूत्रेऽस्मिन् पदद्वयम् एव वर्तते। प्रथमं पा इत्यारभ्य षद सदाम् इत्येतत् पर्यन्तं षष्ठी बहुवचनान्तं। द्वितीयं पिब इत्यारभ्य सीदाः इत्येतत् पर्यन्तं प्रथमा बहुवचनान्तं। पदद्वयम् अस्ति। तत्र द्वन्द्वः समासः वर्तते। पाश्च घ्राश्च धुमाश्च स्थाश्च म्नाश्च दाण्च दृशिश्च अर्तिश्च सर्तिश्च शदश्च सदच इति पाघ्राध्मादयः तेषां पाघ्राध्मादीनाम्। एवमेव द्वितीयपदेपि पिबश्च जिघ्रश्च धमश्च तिष्ठश्च मनश्च यच्छश्च पश्यश्च ऋच्छश्च धौश्च शीयश्च सीदश्च इति पिबजिघ्र इत्यादयः। यथासंख्यम् अन्वयो भवति। पाघ्राध्मादयः अपि पिब जिघ्र धम इत्यादयः अपि
सर्वे समानसंख्याकाः सन्ति। कति सन्ति? पाघ्राध्मास्था म्ना दाण दृश्यर्ति सर्ति षद सदाम् एकादश। एतेषाम् एकादशानां पिबादयः एकादश आदेशाः भवन्ति। ते एते आदेशाः यथासंख्यं भवन्ति। यथासंख्यमनुदेशः समानम्। तेन पा इत्यस्य स्थाने पिबादेशो भवति। पा धातुः भ्वादिगणेपि वर्तते। पा पाने। पा धातुः आदादिगणेपि वर्तते। पा रक्षणे। तत्र भ्वादिगणपठितस्य पा पाने इत्यस्य पिबादेशो भवति शपि प्रत्यये परे। आदादिगणपठितस्य पा रक्षणे इत्यस्य पिबादेशो न भवति, यतोहि तत्र शपो लुग् भवति, षित् प्रत्ययः परो न भवति। पा पाने इत्यस्य पिबादेशो भवति। अग्रे अस्ति घ्रा। घ्रा धातुः घ्रा गन्धोपादाने, हिंदी भाषायां सुंहना इत्यर्थे। तस्य स्थाने जिघ्रादेशो भवति। पा इत्यस्य रूपं पिबादेशे पिबति, घ्रा इत्यस्य रूपं जिघ्रादेशे जिघ्रति। अग्रे वर्तते धुमा धातुः। धुमा शब्दाग्नि संयोगयोः, शब्दे अर्थे अग्नि संयोगे च अर्थे वर्तते। तस्य स्थाने धमः आदेशो भवति। अतः धुमा धातोः लडादिषु सार्वधातुकेषु लकारेषु धमति इत्यादि रूपाणि भवन्ति। धमा इत्यस्य अग्रे वर्तते स्था। धातुपाठे ष्ठा गतिनिवृत्तौ इति वर्तते। शोपदेशः। धात्वादेः शः सः इति मूर्धन्यस्य स्थाने दन्त्यसकारः आदेशो भवति। निमित्तापाये नैमित्तिकस्याप्यपायः इत्यनया परिभाषया ष्टुत्वनिवृत्तिर्भवति। अतः ठकारस्य स्थाने मूलवर्णः थकारः आगच्छति। तर्हि स्था धातुः भवति। तस्यैव स्था धातोः स्थाने तिष्ठ आदेशो भवति। तिष्ठति। स्था इत्यग्रे वर्तते म्न। म्न इत्यस्य स्थाने मनः आदेशो भवति। तस्य रूपं भवति मनति। म्न इत्यस्य अग्रे वर्तते दाण। अणित वर्तते। अणकारस्य इत्संज्ञा अस्ति। धा धातुः अस्ति। धा धातुः भूसंज्ञकः अस्ति। दाधाघ्वदाब्। तस्य स्थाने यच्छ आदेशो भवति। दाण दाने वर्तते। तस्य स्थाने आदेशः भवति यच्छ। यच्छति इति रूपं भवति। ददाति इत्यर्थे यच्छति इति प्रयोगो भवति। यो दा धातुः डुदाय दाने वर्तते जुहोत्यादौ। तस्य स्थाने अयम् आदेशो न भवति। कुतः? तत्र जुहोत्यादौ अपि श्लू शब्देन शितः शपः लुग् भवति, लोपो भवति। श्लू शब्देन लोपो भवति। अतः तस्य तु ददाति इति रूपं भवति जुहोत्यादिकस्य। भ्वादिगणे पठितस्य दाणधानोः धातोः यच्छति इति रूपं भवति। ततः अग्रे अस्ति दृशिः। दृशिर्प्रेक्षणे। प्रेक्षणं दर्शनं। दर्शने अर्थे दृश धातुः वर्तते। तस्य स्थाने पश्य आदेशो भवति। पश्यति। ततः अग्रे वर्तते अर्ति।
अर्ति अर्थात ऋडी धातुः स्तिपा निर्देशः अस्ति। ऋडी धातोः स्थाने ऋडिच्छ आदेशो भवति, ऋडिच्छति इति रूपं जायते। ततः अग्रे वर्तते सर्ति, अत्रापि स्तिपा निर्देशः। सर्ति अर्थात श्री धातोः स्थाने श्री गतौ वर्तते। त अस्य धातोः स्थाने सर्वत्रैव न भवति धौ इति आदेशः, अपितु वेगितायां गतौ धौ इत्यादेशो भवति। वार्तिक बलेन यत्र धातोः वेगेन गमनम् अर्थः धावनं, तत्रैव अर्थे श्री धातोः स्थाने धौ इति आदेशो भवति। धौ आदेशे कृते रूपं भवति धावति। सामान्य गमने मंद गमने श्री धातोः रूपं सरति। अग्रे शद धातुः वर्तते, अत्रैव आगच्छति अग्रे शद धातुः शद शातने। तस्य शद धातोः स्थाने शीय आदेशो भवति, शीयते आत्मनेपदं वक्ष्यति, शीयते इति आत्मनेपदे प्रयोगो भवति। ततः अग्रे अस्ति सद धातुः अयमेव षद्लि विशरण गत्यवसाधनेषु। अस्य सद धातोः स्थाने सीदादेशो भवति, सीद इति आदेशो भवति, रूपं भवति सीदति। तो सद धातोः लटि तिपि शपि अनुबंध लोपे शपः षित्वात् तस्मिन् परतः सदः स्थाने सीदादेशे रूपाणि भवन्ति। सीदति सीदतः सीदन्ति, सीदसि सीदथः सीदथ, सीदामि सीदावः सीदामः। पाघ्राधमा इति सूत्रस्य वृत्तिः लिखिता पादीनां पिबादयः स्युः। पाघ्राधमा इत्यादीनां धातूनां स्थाने यथा संख्यं क्रमेण पिबादयः पिब जिघ्र इत्यादयः आदेशाः भवन्ति। कुत्र भवन्ति? इत संज्ञक शकारादौ प्रत्यये परे। ष्ठिबु क्लमु चमाम शिति इति सूत्रात् शिति इति पदम् अनुवर्तते। तस्य शिति इत्यस्य अर्थः सामान्यतया शिति प्रत्यये परे एतादृशः अर्थो न विवृतः, किन्तु शिति इत्यस्य अर्थः कृतः इत संज्ञक शकारादौ प्रत्यये परे। एतादृशम् अर्थकरणं किमर्थं? लिटि लकारे आत्मने पदे कर्मणि लकारे आत्मने पदं भवति, तत्र प्रथम पुरुषैक वचने तस्य स्थाने एषादेशे सोऽपि षित् भवति, एष षित् अस्ति। तस्मिन् परे विवादयः आदेशाः यथा न स्युः तदर्थं शिति इति यत् अनुवृत्तं पदं तत्र बहुव्रीहिम् अनाश्रित्य श चासौ इच्च षित् इति कर्मधारयः आश्रीयते। तत्र च सप्तम्यन्ततया अंगेन आक्षिप्तः यः प्रत्ययः तद विशेषणतया तदादि विधिर्भवति। अतः शिति प्रत्यये इत्यस्य अर्थो भवति इत संज्ञक शकारः आदिः यस्य तदादि विधिना। तादृशे प्रत्यये परे तादृशः प्रत्ययः शप अस्ति, शपि परे भवन्ति पिवादयः आदेशाः, एषि परे न भवन्ति। तस्य सूत्रस्य अर्थः कृतः सीदति इति लटि लकारे उदाहरणं दत्तम्। उपसर्गबलात् अर्थभेदो जायते इति जानन्ति। सीदति इति गतौ अर्थे वा अवसादे अर्थे वा वर्तते, परन्तु तत्र यदि प्र इत्युपसर्ग योगः क्रियते तर्हि प्रसीदति, प्रसन्नता अर्थो भवति। सप्तसत्यां स्मर्यते प्रयोगः प्रसीद इत्यस्य न स्मर्यते। प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवी चराचरस्य। वारं वारम् एतादृशस्य पदस्य प्रयोगो वर्तते। भवतु अत्रैव पाठविरामो विधीयते।
लिटि लकारेषु लिट् प्रभृतिषु लकारेषु अन्यस्मिन् पाठे रूपाणि वक्ष्यन्ते। ओम शांति शांति शांति।